चैनल को शेयर करें, सब्सक्राइब करें, नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद। सिद्ध मंत्र तंत्र पर आपका स्वागत है। साधकों, आज हम बात करने जा रहे हैं उस देव की जिनके पास स्वर्ग का समस्त धन भंडार है, जो त्रिलोक के कोषाध्यक्ष है, जो यक्षों के राजा है। वे है देव कुबेर। कुबेर देव जिनकी कृपा से दरिद्रता का नाश होता है, घर में लक्ष्मी का स्थायी वास होता है और परिवार को धन समृद्धि की प्राप्ति होती है। यह मंत्र श्रीनाथ सिद्ध तंत्र मंत्र परंपरा से लिया गया है। नाथ योगियों की इस महान परंपरा में कुबेर देव की साधना अत्यंत प्रभावशाली और शीघ्र फलदायी मानी गई है। इस मंत्र में कुबेर देव का आह्वान किया जाता है। उनसे प्रार्थना की जाती है कि वे ब्रह्मयोग की शक्ति से प्रकट हो, धन की वर्षा करे और साधक के परिवार का उत्थान करे। आगच्छन्ति आगच्छन्ति अर्थात आइए पधारिए, यह पुकार जब श्रद्धा से की जाती है तो कुबेर देव की कृपा अवश्य बरसती है। इस मंत्र की विशेषता यह है कि यह केवल व्यक्तिगत धन नहीं मांगता, यह पूरे परिवार के उत्थान की, संपूर्ण कुल की समृद्धि की कामना करता है। युग युगांतर तक धन की प्राप्ति, यही इस मंत्र का सार है। साधना विधि की बात करें, इस मंत्र का जप गुरुवार को प्रारंभ करें। पीले वस्त्र धारण करें, उत्तर दिशा की ओर मुख कर कर बैठे, कुबेर देव का चित्र या यंत्र सामने रखें, पीले पुष्प, पीली मिठाई और धूप दीप अर्पित करें। कम से कम एक माला अर्थात 108 बार इस मंत्र का जाप करें। नियमित 40 दिन की साधना से धन प्राप्ति के मार्ग खुलने लगते हैं। यह सनातन धर्म का वह अमृत ज्ञान है जो हमारे ऋषि मुनियों ने हजारों वर्षों की तपस्या से अर्जित किया और आज यह आप तक पहुंच रहा है। इस मंत्र को श्रद्धा और पूर्ण विश्वास के साथ जपे, भगवान की कृपा अवश्य बरसेगी। जय सनातन, जय नाथ आदेश। साधकों, यदि आप केवल सामान्य ज्ञान से आगे बढ़कर सच्ची साधना के मार्ग पर चलना चाहते हैं तो आज ही सिद्ध मंत्र तंत्र की मेंबरशिप ज्वाइन करें। मेंबरशिप में आपको प्रतिमाह 2 अत्यंत गुप्त और दुर्लभ साधना PDF में मिलेगी। शुभ तिथियों और मुहूर्त की विशेष जानकारी मिलेगी और वह ज्ञान मिलेगा जो इस चैनल पर कभी सार्वजनिक रूप से नहीं आता। यह अवसर उन्हीं साधकों के लिए है जो सच में आगे बढ़ना चाहते हैं। मेंबरशिप का लिंक नीचे डिस्क्रिप्शन में दिया गया है और जिन साधकों ने अभी तक चैनल को सब्सक्राइब नहीं किया, अभी सब्सक्राइब करें, बेल आइकन दबाएं ताकि ऐसा कोई दुर्लभ ज्ञान आपसे छूटे नहीं। धन्यवाद। भानु प्रियंति कुबेर अस्तु अस्तु, मान भानाहित धनम कर्मन्, उत्तीर्णं स परजामिनी, परिवारिक उत्थानं करिष्यति। कुबेर देवा पाय नेत्री सह पठन्ति, मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं, करयन्ति मनु सिद्धान्तिं युग युगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति, विश्वामित्र प्रियं शिष्यं पुकारम्, आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु, मान भानाहित धनं कर्मन्, उत्तीर्णं स परजामिनी, परिवारिक उत्थानं करिष्यति। कुबेर देवा पाय नेत्री सह पठन्ति, मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं, करयन्ति मनु सिद्धान्तिं युग युगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति, विश्वामित्र प्रियं शिष्यं पुकारम्, आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु, मान भानाहित धनं कर्मन्, उत्तीर्णं स परजामिनी, परिवारिक उत्थानं करिष्यति। कुबेर देवा पाय नेत्री सह पठन्ति, मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं, करयन्ति मनु सिद्धान्तिं युग युगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति, विश्वामित्र प्रियं
शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु
मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति
मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति
ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु
इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी
परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं
करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं
शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु
मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति
मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी पारिवारिक उत्थानं करिष्यति कुबेरदेवापाय नेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति
ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन्। उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति। कुबेरदेवापाय नेत्री सह पठन्ति। मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं। करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते। धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति। विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति। प्रियम् अर्ति धनम् अर्तु अर्तु
इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी अगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् अगच्छन्ति अगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी
पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति प्रियम् अर्ति धनम् अर्तु इति सिद्धम्। भानुप्रियन्ति कुबेर अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी पारिवारिक उत्थानं करिष्यति। कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति सुब्रह्मण्यं
करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम् भानुप्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं स परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवापायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामि ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं
शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। भानु प्रियन्ति कुबेर अस्तु अस्तु मानभानाहितधनं कर्मन् उत्तीर्णं सह परजामिनी परिवारिक उत्थानं करिष्यति कुबेरदेवा पायनेत्री सह पठन्ति मायावी जनं संसारं पाच्छतातन्ति शुभ्रमणीयं करयन्ति मनुसिद्धान्तिं युगयुगान्तरं जते धनं प्रियम् अर्ति ब्रह्मयामी ब्रह्मयोगी आगच्छन्ति विश्वामित्रप्रियं शिष्यं पुकारम् आगच्छन्ति आगच्छन्ति प्रियम् अर्ति धनम् अर्तु अर्तु इति सिद्धम्। चैनल को शेयर करें, सब्सक्राइब करें, नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद।